व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। कृष्णद्वैपायनं व्यासं सर्वलोकहिते रतं वेदाब्जभास्करं वन्दे शमादिनिलयं मुनिं। वेदव्यासं स्वात्मरूपं सत्यसन्धं परायणं शान्तं जितेन्द्रियक्रोधं सशिष्यं प्रणमाम्यहम्। अचतुर्वदनो ब्रह्म द्विबाहुरपरो हरिः अफाललोचनः शम्भुः भगवान् बादरायणः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ब्रह्मसूत्रकृते तस्मै वेदव्यासाय वेधसे ज्ञानशक्त्यवताराय नमो भगवतो हरेः। व्यासः समस्तधर्माणां वक्ता मुनिवरेडितः चिरञ्जीवी दीर्घमायुः ददातु जटिलो मम। प्रज्ञाबलेन तपसा चतुर्वेदविभाजकः कृष्णद्वैपायनो यश्च तस्मै श्रीगुरवे नमः। जटाधरस्तपोनिष्ठः शुद्धयोगो जितेन्द्रियः कृष्णाजिनधरः कृष्णः तस्मै श्रीगुरवे नमः। भारतस्य विधाता च द्वितीय इव यो हरिः हरिभक्तिपरो यश्च तस्मै श्रीगुरवे नमः। जयति पराशरः सूनुः सत्यवती हृदयनन्दनो व्यासः यस्यास्य कमलगलितं भारतममृतं जगत्पिबति। वेदविभागविधात्रे विमलाय ब्रह्मणे नमो विश्वदृशे सकलधृतिहेतुसाधनसूत्रसृजे सत्यवत्यभिव्यक्तिमते। वेदान्तवाक्यकुसुमानि समानि चारु जग्रन्थसूत्रनिचयेन मनोहरेण मोक्षार्थिलोकहितकामनया मुनिर्यः तं बादरायमहं प्रणमामि भक्त्या। श्री वेदव्यास भगवान की जय। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। कृष्णद्वैपायनं व्यासं सर्वलोकहिते रतं वेदाब्जभास्करं वन्दे शमादिनिलयं मुनिं। वेदव्यासं स्वात्मरूपं सत्यसन्धं परायणं शान्तं जितेन्द्रियक्रोधं सशिष्यं प्रणमाम्यहम्। अचतुर्वदनो ब्रह्म द्विबाहुरपरो हरिः अफाललोचनः शम्भुः भगवान् बादरायणः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ब्रह्मसूत्रकृते तस्मै वेदव्यासाय वेधसे ज्ञानशक्त्यवताराय नमो भगवतो हरेः। व्यासः समस्तधर्माणां वक्ता मुनिवरेडितः चिरञ्जीवी दीर्घमायुः ददातु जटिलो मम। प्रज्ञाबलेन तपसा
चतुर्वेद विभाजकः कृष्णद्वैपायनो यश्च तस्मै श्री गुरवे नमः। जटाधरस्तपोनिष्ठः शुद्धयोगो जितेन्द्रियः कृष्णाजिनधरः कृष्णः तस्मै श्री गुरवे नमः। भारतस्य विधाता च द्वितीय इव यो हरिः हरिभक्तिपरो यश्च तस्मै श्री गुरवे नमः। जयति पराशरसूनुः सत्यवती हृदयनन्दनो व्यासः यस्यास्य कमलगलितं भारतममृतं जगत्पिबति। वेदविभागविधात्रे विमलाय ब्रह्मणे नमो विश्वदृशे। सकलधृतिहेतुसाधनसूत्रसृजे सत्यवत्यभिव्यक्तिमते। वेदान्तवाक्यकुसुमानि समानि चारु जग्रन्थसूत्रनिचयेन मनोहरेण। मोक्षार्थिलोकहितकामनया मुनिर्यः तं बादरायमहं प्रणमामि भक्त्या। श्री वेदव्यास भगवान की जय। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। कृष्णद्वैपायनं व्यासं सर्वलोकहिते रतं वेदाब्जभास्करं वन्दे शमादिनिलयं मुनिम्। वेदव्यासं स्वात्मरूपं सत्यसन्धं परायणं शान्तं जितेन्द्रियक्रोधं सशिष्यं प्रणमाम्यहम्। अचतुर्वदनो ब्रह्म द्विबाहुरपरो हरिः अफाललोचनः शम्भुः भगवान् बादरायणः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ब्रह्मसूत्रकृते तस्मै वेदव्यासाय वेधसे ज्ञानशक्त्यवताराय नमो भगवतो हरेः। व्यासः समस्तधर्माणां वक्ता मुनिवरेडितः चिरञ्जीवी दीर्घमायुः ददातु जटिलो मम। प्रज्ञाबलेन तपसा चतुर्वेद विभाजकः कृष्णद्वैपायनो यश्च तस्मै श्री गुरवे नमः। जटाधरस्तपोनिष्ठः शुद्धयोगो जितेन्द्रियः कृष्णाजिनधरः कृष्णः तस्मै श्री गुरवे नमः। भारतस्य विधाता च द्वितीय इव यो हरिः हरिभक्तिपरो यश्च तस्मै श्री गुरवे नमः। जयति पराशरसूनुः सत्यवती हृदयनन्दनो व्यासः यस्यास्य कमलगलितं भारतममृतं जगत्पिबति। वेदविभागविधात्रे विमलाय ब्रह्मणे नमो विश्वदृशे। सकलधृतिहेतुसाधनसूत्रसृजे सत्यवत्यभिव्यक्तिमते। वेदान्तवाक्यकुसुमानि समानि चारु जग्रन्थसूत्रनिचयेन मनोहरेण। मोक्षार्थिलोकहितकामनया मुनिर्यः तं बादरायमहं प्रणमामि भक्त्या। श्री वेदव्यास भगवान की जय।
व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः कृष्णद्वैपायनं व्यासं सर्वलोकहिते रतं वेदाब्जभास्करं वन्दे शमादिनिलयं मुनिं वेदव्यासं स्वात्मरूपं सत्यसन्धं परायणं शान्तं जितेन्द्रियक्रोधं सशिष्यं प्रणमाम्यहम् अचतुर्वदनो ब्रह्म द्विबाहुरपरो हरिः अफाललोचनः शम्भुः भगवान् बादरायणः शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः ब्रह्मसूत्रकृते तस्मै वेदव्यासाय वेधसे ज्ञानशक्त्यवताराय नमो भगवतो हरेः व्यासः समस्तधर्माणां वक्ता मुनिवरेडितः चिरञ्जीवी दीर्घमायुः ददातु जटिलो मम प्रज्ञाबलेन तपसा चतुर्वेद विभाजकः कृष्णद्वैपायनो यश्च तस्मै श्री गुरवे नमः जटाधरस्तपोनिष्ठः शुद्धयोगो जितेन्द्रियः कृष्णाजिनधरः कृष्णः तस्मै श्री गुरवे नमः भारतस्य विधाता च द्वितीय इव यो हरिः हरिभक्तो हरिभक्तिपरो यश्च तस्मै श्री गुरवे नमः जयति पराशरसूनुः सत्यवती हृदयनन्दनो व्यासः यस्यास्य कमलगलितं भारतममृतं जगत् पिबति वेदविभागविधात्रे विमलाय ब्रह्मणे नमो विश्वदृशे सकलधृतिहेतुसाधनसूत्रसृजे सत्यवत्यभिव्यक्तिमते वेदान्तवाक्यकुसुमानि समानि चारु जग्रन्थसूत्रनिचयेन मनोहरेण मोक्षार्थिलोकहितकामनया मुनिर्यः तं बादरायमहं प्रणमामि भक्त्या। श्री वेदव्यास भगवान की जय। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः कृष्णद्वैपायनं व्यासं सर्वलोकहिते रतं वेदाब्जभास्करं वन्दे शमादिनिलयं मुनिं वेदव्यासं स्वात्मरूपं सत्यसन्धं परायणं शान्तं जितेन्द्रियक्रोधं सशिष्यं प्रणमाम्यहम् अचतुर्वदनो ब्रह्म द्विबाहुरपरो हरिः अफाललोचनः शम्भुः भगवान् बादरायणः शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः ब्रह्मसूत्रकृते तस्मै वेदव्यासाय वेधसे ज्ञानशक्त्यवताराय नमो भगवतो हरेः व्यासः समस्तधर्माणां वक्ता मुनिवरेडितः चिरञ्जीवी दीर्घमायुः ददातु जटिलो मम प्रज्ञाबलेन तपसा
चतुर्वेद विभाजकः कृष्णद्वैपायनो यश्च तस्मै श्री गुरवे नमः। जटाधरस्तपोनिष्ठः शुद्धयोगो जितेन्द्रियः कृष्णाजिनधरः कृष्णः तस्मै श्री गुरवे नमः। भारतस्य विधाता च द्वितीय इव यो हरिः हरिभक्तो हरिभक्तिपरो यश्च तस्मै श्री गुरवे नमः। जयति पराशरसूनुः सत्यवती हृदयनन्दनो व्यासः यस्यास्य कमलगलितं भारतममृतं जगत्पिबति। वेदविभागविधात्रे विमलाय ब्रह्मणे नमो विश्वदृशे। सकलधृतिहेतुसाधनसूत्रसृजे सत्यवत्यभिव्यक्तिमते। वेदान्तवाक्यकुसुमानि समानि चारु जग्रन्थसूत्रनिचयेन मनोहरेण। मोक्षार्थिलोकहितकामनया मुनिर्यः तं बादरायमहं प्रणमामि भक्त्या। श्री वेदव्यास भगवान् की जय। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। कृष्णद्वैपायनं व्यासं सर्वलोकहिते रतं वेदाब्जभास्करं वन्दे शमादिनिलयं मुनिम्। वेदव्यासं स्वात्मरूपं सत्यसन्धं परायणं शान्तं जितेन्द्रियक्रोधं सशिष्यं प्रणमाम्यहम्। अचतुर्वदनो ब्रह्म द्विबाहुरपरो हरिः अफाललोचनः शम्भुः भगवान् बादरायणः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ब्रह्मसूत्रकृते तस्मै वेदव्यासाय वेधसे ज्ञानशक्त्यवताराय नमो भगवतो हरेः। व्यासः समस्तधर्माणां वक्ता मुनिवरेडितः चिरञ्जीवी दीर्घमायुः ददातु जटिलो मम। प्रज्ञाबलेन तपसा चतुर्वेद विभाजकः कृष्णद्वैपायनो यश्च तस्मै श्री गुरवे नमः। जटाधरस्तपोनिष्ठः शुद्धयोगो जितेन्द्रियः कृष्णाजिनधरः कृष्णः तस्मै श्री गुरवे नमः। भारतस्य विधाता च द्वितीय इव यो हरिः हरिभक्तो हरिभक्तिपरो यश्च तस्मै श्री गुरवे नमः। जयति पराशरसूनुः सत्यवती हृदयनन्दनो व्यासः यस्यास्य कमलगलितं भारतममृतं जगत्पिबति। वेदविभागविधात्रे विमलाय ब्रह्मणे नमो विश्वदृशे। सकलधृतिहेतुसाधनसूत्रसृजे सत्यवत्यभिव्यक्तिमते। वेदान्तवाक्यकुसुमा